कोविड सूच्यौषधीकरणाभियाने अद्य भारतेन इतिहासः रचयिष्यते। अद्य पर्यन्तं शतकोटि संख्याकाः जनाः सूच्यौषधेन लाभान्विताः भविष्यन्ति इति आशा अस्ति। प्रधानमंत्री नरेंद्र मोदी गतदिने वैश्विक तैल वातीन्धन क्षेत्रस्य मुख्य कार्यकार्यधिकारिभिः विशेषज्ञैश्च साकं दृश्यश्रव्य संवादतन्त्रेण संवादं कृतवान्। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्य संवादतन्त्रेण नवदिल्ल्याः अखिल भारतीय आयुर्विज्ञान संस्थानस्य झज्जर परिसरे स्थिते राष्ट्रीय कैंसर संस्थाने इन्फोसिस फाउंडेशन विश्राम सदनस्य उद्घाटनं करिष्यति। इन्फोसिस फाउंडेशन संस्थया निगमित सामाजिकोत्तरदायित्वस्य भागरूपेण विश्राम सदनस्य निर्माणं कृतमस्ति। उत्तराखण्डे आपद्वर्षायाः कारणात् मृतकानां संख्या विवर्ध्य 52 अभवत्। कुमाऊं मण्डलस्य विभिन्नक्षेत्रेषु अवकरात् 6 शवाः निष्कासिताः। एतस्मिन् मण्डले अधुना यावत् 49 जनानां मृत्युः अभवत्, 5 जनाः लुप्ताः च सन्ति। ICC 20x20 विश्वचषक स्पर्धायां दुबय्यां भारतेन ऑस्ट्रेलिया दलं 8 क्रीडकैः पराजित्य स्वीया द्वितीया अभ्यासस्पर्धा जिता। रोहित शर्मणा 60 धावनाङ्काः अर्जिताः। अभिवादये, अहमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। कोविड सूच्यौषधीकरणाभियाने अद्य भारतम् इतिहासं रचयिष्यति। अद्य पर्यन्तं शतकोटि संख्याकाः जनाः सूच्यौषधेन लाभान्विताः भविष्यन्ति इति आशास्यते। स्वास्थ्य मन्त्रालयेन ऐतिहासिक क्षणस्य कृते सज्जा कृतास्ति। कोरोना योद्धॄणां सम्माने शताधिकानि स्मारकानि त्रिवार्णिकानि भविष्यन्ति। विमानपत्तनेषु, विमानेषु, नौपोतेषु, बस मेट्रो रेल स्थानकेषु एतदर्थं युगपत् घोषणा भविष्यति। स्वास्थ्य मंत्री मनसुख मांडविया ट्वीट माध्यमेन उक्तवान् यत् देशः सूच्यौषध शतकं निर्माति। एतस्मिन् स्वर्णिमे अवसरे सहभागितायै देशवासिनः प्रार्थयन्ते यत् ये अधुनावधि सूच्यौषधं न स्वीकृतवन्तः ते तत्कालमेव एतत् स्वीकृत्य भारतस्य एतस्याम् ऐतिहासिक्यां स्वर्णिमायां सूच्यौषधीकरणयात्रायां स्वकीयं योगदानं कुर्युः। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्य संवादतन्त्रेण नवदिल्ल्याः अखिल भारतीय आयुर्विज्ञान संस्थानस्य झज्जर परिसरे स्थिते राष्ट्रीय कैंसर संस्थाने इन्फोसिस फाउंडेशन विश्राम सदनस्य उद्घाटनं करिष्यति। ततः सः जनान् संबोधयिष्यति। इन्फोसिस फाउंडेशन संस्थया निगमित सामाजिकोत्तरदायित्वस्य भागरूपेण विश्राम सदनस्य निर्माणं कृतमस्ति। एतस्मिन् सदने 806 शय्याः सन्ति। एतस्य उद्देश्यं कर्करोगिभ्यः तैः सहकृतेभ्यः च वातानुकूलितायाः आवाससुविधायाः प्रदानमस्ति। एतस्य निर्माणे संस्थया 93 कोटि रूप्यकाणि व्ययितानि। अद्य उद्घाटन समारोहस्य अवसरे केन्द्रीयः स्वास्थ्य परिवार कल्याण मंत्री मनसुख मंडाविया, हरियाणायाः मुख्यमंत्री मनोहर लाल खट्टरः, इन्फोसिस फाउंडेशन संस्थायाः अध्यक्षा सुधामूर्तिः च उपस्थिताः भविष्यन्ति। प्रधानमंत्री नरेंद्र मोदी गतदिने वैश्विक तैल वातीन्धन क्षेत्रस्य मुख्य कार्यकार्यधिकारिभिः विशेषज्ञैः च साकं दृश्यश्रव्य संवादतन्त्रेण संवादं कृतवान्। प्रधानमंत्री गतेषु 7 वर्षेषु तैलवातीक्षेत्रयोः कृतानि संशोधनानि अभिलक्ष्य विस्तरेण चर्चां कृतवान्। अत्र उपवेशने येषु विषयेषु प्रमुखतया चर्चा जाता तेषु अन्यतमाः आसन् अन्वेषणम्, अनुज्ञापत्र नीतिः, वाती विपणनं, कृष्णांगार खनिज संबद्धाः मीथेन वाती नीतयः, कृष्णांगार वातीकरणं, भारतीय वाती विनिमये
सद्यस्तनीयानि संशोधनानि च। तेन उक्तं यत् भारतं तैलवाती क्षेत्रयोः आत्मनिर्भरं कर्तुम् एतानि संशोधनानि सततं भविष्यन्ति। श्रीमोदी अवदत् यत् भारतं मुक्तायाः आशावादस्य अवसराणां च भूमिः अस्ति। नूतनैः विचारैः नवाचारैः च वयं भरिताः स्मः। अत्र अवसरे रोसनेफ्टस्य अध्यक्षः डॉक्टर इगोर सेचिनः, सऊदी अरामको अध्यक्षः अमीन नासरः, ब्रिटिश पेट्रोलियम इत्यस्य प्रमुखः बर्नार्ड लूनी, IHS आपणस्य उपाध्यक्षः डॉक्टर डेनियल येर्गिनः च उपस्थिताः आसन्। एतान् अतिरिच्य शलम्बर्गर लिमिटेड इत्यस्य ओलिवियर ले प्यूचः, रिलायंस इंडस्ट्रीज लिमिटेड अध्यक्षः प्रबंधन निदेशकः मुकेश अंबानी, वेदांत लिमिटेड अध्यक्षः अनिल अग्रवालः, अन्ये च अनेके अधिकारिणः उपस्थिताः आसन्। प्रधानमंत्री नरेंद्र मोदी वैश्विक तैल वातीन्धन क्षेत्रस्य मुख्य कार्यकार्यधिकारिभिः विशेषज्ञैः च साकं संवादस्य अनन्तरं ट्वीट सन्देशद्वारा उक्तवान् यत् वैश्विक तैल वातीन्धन क्षेत्रयोः प्रमुखैः हितधारकैः सह उपयोगी संवादः अभवत्। ते विभिन्नेषु विषयेषु स्वकीयान् अन्तर्दृष्टिपूर्णान् विचारान् प्रकाशितवन्तः। अहं भारते आर्थिकान् अवसरान्, अस्माकं देशे जायमानान् परिष्कारान् च अभिलक्ष्य उक्तवान्। कोरोना योद्धॄणां स्वास्थ्यकर्मिणां कृते प्रधानमंत्री निर्धन कल्याण पैकेज इत्येषाम् अभिरक्षा योजना भूयः अपि 80+100 दिनानां कृते वर्धिता। योजनायाः अन्तर्गतम् अधुनावधि 1351 च जनाः लाभान्विताः जाताः। एषा अभिरक्षा योजना गतवर्षे मार्च मासे 30 दिनाङ्कतः प्रवर्तिता। राष्ट्रपतिः रामनाथ कोविन्दः बिहारस्य 3 दिवसीय यात्रायामस्ति। राष्ट्रपतिः अद्य बिहार विधानसभा भवनस्य शताब्दी समारोहे भागं ग्रहीष्यति। राष्ट्रपतिः रामनाथ कोविन्दः 100 वार्षिकी स्मारक स्तम्भस्य आधारशिलाम् अपि स्थापयिष्यति। विधानसभा परिसरे बोधिवृक्षस्य रोपणम् अपि करिष्यति। विधानसभायाः अध्यक्षः उक्तवान् यत् शताब्दी समारोहे नूतन सन्ततयः विधानसभायाः इतिहासेन परिचिताः भविष्यन्ति। बिहारस्य गौरवपूर्णम् इतिहासं विश्वस्य समक्षं प्रस्तोतुं शताब्दी वर्षम् ऐतिहासिकं भविष्यति। उत्तराखण्डे आपत्वर्षायाः कारणात् मृतकानां संख्या विवर्ध्य 52 अभवत्। कुमाऊं मण्डलस्य विभिन्न क्षेत्रेषु अवकरात् 6 शवाः निष्कासिताः। एतस्मिन् मण्डले अधुना यावत् 49 जनानां मृत्युः अभवत्। 5 जनाः लुप्ताः च सन्ति। प्राकृतिक आपत्सु 17 जनाः व्रणिताः सन्ति इति संसूच्यते। नैनीताले 28 जनाः कालकवलिताः सन्ति। सुरक्षाकार्याणि तीव्रगत्या प्रचलन्ति। राष्ट्रियापत्मोचनबलैः 1030 जनाः सुरक्षिताः। केरलप्रदेशे निरन्तर जायमानायां वर्षायां न्यूनता आगता अस्ति। ऋतुविभागानुसारेण आगामी दिवसेषु वर्षायां न्यूनता भविष्यति इति अनुमीयते। इडुक्की, कोट्टायम, पत्तनमतिट्टा क्षेत्रेषु ह्यः ऑरेंज अलर्ट इति समावधानता संकेतः प्रसारितः अस्ति। प्रशासनेन नद्याः तटे निवास कुर्वद्भ्यः जनेभ्यः समावधानता कर्तुं निवेदितम्। राज्ये आपत्वर्षायाः कारणात् अधुना यावत् 39 जनाः मृत्युमुपगताः। विदेशमन्त्री एस जयशंकरः इस्राएल देशस्य प्रधानमन्त्रिणं नफ्ताली बेनेटम् अमिलत्। स्वीये ट्वीटालेखे अलिखत् यत् द्वयोः देशयोः मध्ये रणनीतिक सन्धिं वर्धयितुं प्रधानमन्त्रिणः बेनेटस्य वक्तव्यम् उत्साहजनकम् आसीत्। विदेशमन्त्रिणा कथितं यत् भारतम् इस्राएल देशः च आगामिभ्यः 30 वर्षेभ्यः योगदानं कृत्वा स्वकीय स्वप्नं साकारं कर्तुं कार्यं करिष्यतः।
डॉक्टर जयशंकरः इस्रायेलस्य राष्ट्रपतिम् इसाक् हर्जोगम् अपि मिलितवान्। विदेशमन्त्री वीराणां स्मृतौ एकस्याः स्मारकपट्टिकायाः अनावरणम् अपि अकरोत्। एते वीराः 1928 वर्षे सितंबर मासे तब्सोरस्य युद्धे भागं गृहीतवन्तः। अधुना विदेशमन्त्री इस्रायेलदेशस्य 5 दिवसीयायां यात्रायाम् अस्ति। ICC 20x20 विश्वचषकस्पर्धायां दुबय्यां भारतेन ऑस्ट्रेलियादलं 8 क्रीडकैः पराजित्य स्वीया द्वितीया अभ्यासस्पर्धा जिता। रोहित शर्मणा 6 धावनाङ्काः अर्जिताः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।